सुदाक्षाविनं तिक्तमप्यप्रियन्तं हनुमन्तं बहुशादिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथं नमामीश्वरं सद्गुरुं साईनाथम् अपदापहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् हनुमान् अञ्जनासूनु वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः सिंहाक्षो वलितविक्रमः उदविक्रमश्चैव सीताशोकविनाशितः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् गोष्ठदेववारासिं रसकेतराक्षसं रामायण महामाला रत्नं वन्दे निरात्मजं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र नमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमतराक्षसान्तकं मनोजवं मार्गतुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं मातात्मजं मातरयोधमुख्यं श्रीरामदूतं शिरसा नमामि अञ्जनावर्धनं वीरं जानकीसूदनासनं अतिसमक्षहन्तारं वन्दे लङ्काभयङ्करं बुद्धिबलं यशोधैर्यं निर्भयत्वमरोगता अजास्यं वाक्पटुकोश्च कर्मस्मरणा भवेत् श्री सच्चिदानन्द सद्गुरु